दत्वा राज्यं तदा तस्मै देवायन्द्र पुरोगमाः स्वकीयैर् वाहनै सर्वे जग्मो स्वान्यालयाणि ते गतेषु तेषु देवेषु पृथिव्यां पृथिवीपते धर्मराज्यं बभूवात प्रजाश्च सुकीतास्तथा पर्जन्यकालवर्षी च धरधान्यगुणावृता आदपाफलपुष्पाड्या बभूवो सुखदा सदा गावश्च क्षीरसम्पन्ना घटोऽग्न्यः कामदा नृणां नद्य सुमार्गगा स्वच्छाः शीतोधा खगसंयुताः ब्राह्मणा वेदतत्त्वाश्च यज्ञकर्मरतास्तथा क्षत्रियधर्मसंयुक्ता दानाध्ययनतत्पराः शस्त्रविद्यारता नित्यं प्रजारक्षणतत्पराः न्यायदण्डधरा सर्वे राजानशमसंयुताः अविरोधस्तु भूतानां सर्वेषां सम्बभूवः आकराधनदानॄणां व्रजागोयूतसंयुताः ब्राह्मणा क्षत्रिया वैश्या शूद्राश्च नृपसत्तम देवी भक्ति परा सर्वे सम्बभूवोर्धरातले सर्वत्र यज्ञयोपाश्च मण्डपाश्च मनोहराः मखैपूर्णाधराश्चासन् ब्राह्मणे क्षत्रियैकृतैः पतिव्रतधरा नार्यः सुशीला सत्यसंयुताः पितृभक्तिपरा पुत्रा आसन् धर्मपरायणाः न पाखण्डं न वा धर्मः कुत्रापि पृथिवीतले वेदवादा शास्त्रवादा नान्ये वादास्तथा भवन् कलहो नैव केषाञ्चिन् न दैन्यं नाशुभामतिः सर्वत्र सुखिनो लोकः सर्वत्र सुखिनो लोकाः काले च मरणं तथा सुहृदां न वियोगश्च नापदश्च कदाचन नानावृष्टिर्न दुर्भिक्षं न मारिदुःखदा नृणां न रोगो न च मात्सर्यं न विरोध परस्परम् सर्वत्र सुखसम्पन्ना नरा नार्य सुखान्विताः क्रीडन्ति मानवा सर्वे स्वर्गे देव गण इव न चौरा न च पाखण्डा वञ्चका दम्भकास्तथा पिशूनालम्पटास्तब्धा न बभूवोस्तदा नृप न वेदद्वेषिणः पापा मानवा पृथिवीपते सर्वधर्मरता नित्यं द्विजसेवापरायणाः त्रिधा त्वा सृष्टिधर्मस्य त्रिविधब्राह्मणास्ततः सात्विका राजसाश्चैव तमसाश्च तथा परे सर्वे वेदविदो दक्षाः सात्विका सत्त्ववृत्तयः
प्रतिग्रहविहीनाश्च दयादमपरायणाः यज्ञांस्ते सात्विकैरन्नैः कुर्वाणा धर्मतत्पराः पुरोढा शवीधानैश्च पशुभिर्न कदाचन दानमध्ययनञ्चैव यजनं तु तृतीयकम् त्रिकर्मरसिकास्ते वै सात्विका ब्राह्मणा नृप राजसा वेदविद्वांसः क्षत्रियाणां पुरोहिताः षट्कर्मनिरता सर्वे विधिवन् मांसभक्षकाः यजनं याजनं दानं तथैव च प्रतिग्रहः अध्ययनं तु वेदानां तथैवाध्यापनं तु षट् तामसा क्रोधसंयुक्ता रागद्वेषपरा पुनः राज्ञां कर्म करानित्यं किञ्चिदध्ययने रताः महिषे निहते सर्वे सुखिनो वेदतत्पराः बभूवो व्रत निष्णाता धानधर्मपरास्तथा क्षत्रियपालने युक्ता वैश्यवणिजवृत्तयः ऋषिवाणिज्यगो रक्षा तुसीदवृत्तयः परे एवं प्रमोदितो लोको महिषे विनिपातिते अनुद्वेहप्रजानां वै सम्बभूव धनागमः बहुक्षीराशुभागावो नद्यश्चैव बहुदकाः वृक्षा बहुफलाश्चासन् मानवा रोगवर्जिताः नाधयो नेतय क्वापि प्रजानां दुःखदायकाः निधनमुपयान्ति प्राणिनस्तेऽप्यकाले सकलविभवयुक्ता रोगहीना सदैव निगमविहितधर्मे तत् पराश्चण्डिकायाश्चरणसरसिजानां सेवने दत्तचित्ताः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां पञ्चमस्कन्धे महिषवधानन्तरं पृथिवीसुखवर्णनं नाम विंशोऽध्यायः।